एषः कः एषः चषकः चषकः अत्र अस्ति चषकः अत्र अस्ति चषकः अत्र अस्ति पुस्तकं पुस्तकम् अत्र अस्ति पुस्तकम् अत्र अस्ति अङ्कनी अङ्कनी अत्र अस्ति गजः गजः अत्र अस्ति अत्र showed you before पाञ्चालिका पाञ्चालिका अत्र अस्ति पाञ्चालिका is a dog पाञ्चालिका अत्र अस्ति अत्र पाञ्चालिका कुत्र अस्ति if you want to ask a question use कुत्र पाञ्चालिका कुत्र अस्ति पाञ्चालिका अत्र अस्ति गजः कुत्र अस्ति गजः अत्र अस्ति चषकः कुत्र अस्ति चषकः अत्र अस्ति गजः कुत्र अस्ति गजः अत्र अस्ति गजः कुत्र अस्ति गजः अत्र अस्ति गजः कुत्र अस्ति गजः तत्र अस्ति चषकः चषकः कुत्र अस्ति चषकः तत्र अस्ति तत्र तत्र farther away तत्र अत्र closer to you अत्र तत्र and all of you unmute and say repeat after me अत्र with the action अत्र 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 क्षमस्व तत्र तत्र with action तत्र चषकः तत्र अस्ति you ask a question कुत्र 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 चषकः कुत्र अस्ति with action कुत्र कुत्र ग्लास चषकः लेखनी अत्र अस्ति okay now vayuh vayu is air vayuh now unmute okay sir everybody stand mute vayuh atra asti vayuh tatra asti like air everywhere atra asti tatra asti vayuh sarvatra is everywhere vayuh sarvatra asti vayuh sarvatra asti we learned 4 new terms, right? Atra, closer. Tatra, further. Sarvatra, everywhere. Devaha, God. Devaha, sarvatra asti. Devaha, sarvatra asti. And question form is kutra.